पवमान सूक्तपाठेन गृहस्य परितः दुग्धमिश्रित जलधारां कुर्यात्। ॐ पुनन्तु मा पितरः सौम्यासः पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुखा पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुखा विश्वमायुर्यश्रनवे अग्न आयुगौखी पवस आ सुवोर्जमिखं चनः आरे बाधस्वदुच्छूनाम पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वा भूतानि जातवेदः पुनीहिम पवित्रेण पुनीहिम शुक्रेण देव दीयत अग्ने क्रत्वा क्रतुं रनुं यत्ते पवित्र मरच्छिख यज्ञे विततमन्तरा ब्रह्मतेन पुनातु मा उभाभ्यां देव सवितः पवित्रेण सवेन च मां पुनीहि विश्वतः वैश्वदेवी पुनति देव्यागाद यस्यामिम बहवयस्तन्वो वीतपृष्ठाः तया मदन्तः सदमा देखु वयगं श्यामपतयो रयिणाम। प्रार्थना पहली प्रार्थना। देव्यो देवा मुनीन्द्र भुवनपतयो दानवा सर्वसिद्धाः यक्षा रक्षांसि नागा गरुडमुखखगा गुह्यका देवदेवाः डाकिन्यो देववैश्या हरिदधिपतयो मातरो विघ्ननाथा प्रेताः भूताः पिशाचाः पितृवननगरात् यादीपाः क्षेत्रपालाः ते गृह्णन्तु बलिं सर्वे तृप्तायान्तु बलिर्नमः। क्षमा प्रार्थना। भूतानि यानि वसन्ति तानि बलिं गृहीत्वा विधिवत् प्रयुक्तम् अन्यत्र वासं परिकल्पयन्तु क्षमन्तु तान्यत्र नमो अस्तु तेभ्यः।